अनैककर्मक वत्सरो वत्सलो वत्सी रत्नगर्भो धनीश्वरः धर्मगुप्तर्मकृद्धर्मी शतसक्षरमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः नमस्तिदेवि सत्त्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवनुद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतनुर्गोप्ता कवीन्द्रो भूरिदक्षिणः सोमगोमृतपः सोमः पुरुषित्पुरुषस्तमः विनयोदय सत्यसङ्गो दाशार्हस्तात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदतिशयोऽन्तकः आनन्दो नन्दनो नन्दः सत्यधर्मत्रिविक्रमः महर्षिः कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रुतशाध्यक्षो महाशृङ्गकृतान्तकृत महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुक्षो गभीरो गहनो गुप्तश्चक्रगदाधरः वेदात्वाङ्गोचितकृष्णो दृढसङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुद्धारुणो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः